ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रारहन्ति च नैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वरप्रकरणं पठन्तः स्मः। स्वरप्रकरणेपि अत्र प्रत्ययस्वरप्रकरणम् अस्माभिः पठ्यमानं वर्तते। तत्र प्रत्ययस्वरप्रकरणस्यास्य अस्माकं क्रमे चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे सर्वादौ ह्रस्वनुड्भ्यां मतुप् इत्यत्र वार्तिकं पठितं रेशब्दाच्च तत्पठितं। रेशब्दात् परतः यः मतुप् तस्य उदात्तः भवति अच्। तत्र रेवाम् इन्द्रे वदः इति उदाहरणं दृष्टम्। तदनन्तरं नामन्यदर्स्यामिति अग्रिमं सूत्रं पठितं। मतुपि यो ह्रस्वः तदन्तात् अन्तोदात्तात् परः नाम उदात्तः वा चेतन्ति सुमतीनाम् इति तत्र उदाहरणं पठितं। ततः न्याश्छन्दसि बहुलम् इति अग्रिमं सूत्रं पठितं। न्याः परः नाम उदात्तः वा इति अस्य अर्थः दृष्टः। अभिभजन्तीनाम् इत्यत्र विकल्पेन उदात्तविधानं दृष्टम्। ततः उक्तं वेत्युक्तेर्नेह जयन्तीनां मरुतो यन्तु। अत्र नामन्यदर्स्याम् इति नैव, अत्र उदात्तः न भवति इत्युक्तं बहुलग्रहणसामर्थ्यात्। ततः षट्चतुर्भ्यो हलादिः इति सूत्रं पठितं। एभ्यः हलादिर्विभक्तिः उदात्तः इति अर्थः दृष्टः। आषड्भिर्हूयमानः त्रिभिष्टुं देव इति उदाहरणद्वयम् अत्र दृष्टं। ततः न गोष्वन्साववर्णराडङ्कृद्भ्यः इति सावेकाचस्तृतीयादिर्विभक्तिः इत्यादीनां निषेधः पठितः। गोष्वन्साववर्णराडङ्कृद्भ्यः प्रागुक्तं न स्यात् इति शेषपूर्णेन सूत्रार्थः उक्तः। गवां शता गोभ्योद्गातुः शुनश्चिच्छेषम् एवं खलु। ततः सौ प्रथमैकवचने अवर्णान्तात् इत्यस्य उदाहरणं तेभ्यो द्युम्नं तेषां पाहि श्रुधी हवम्। ततश्च सूत्रस्य अन्यानि अपि उदाहरणानि, यथा राज इत्यस्य राजा, ततः प्राञ्च इत्यस्य प्राञ्च, कृङ् इत्यस्य कृञ्च, कृत् इत्यस्य कृता, इमान्यपि अन्यानि उदाहरणानि तत्र दृष्टानि, यत्र प्रागुक्तस्य स्वरविधानस्य सावेकाचस्तृतीयादिर्विभक्तिः इत्याद्युक्तस्य स्वरविधानस्य निषेधः कृतः। ततः परं दिवो झल् इति अग्रिमं सूत्रं पठितं। दिवः पराझलादिर्विभक्तिः नोदात्ता इति सूत्रस्य अस्य अर्थः दृष्टः। तत्र द्युभिः अक्तुभिः, द्युभिः इति उदाहरणं पठितं। दरकृत्यं च दृष्टं। झलिति किम् उपत्वाग्ने दिवे दिवे, अत्र
ङे इति झलादिर्न भवति, अतः अयं निषेधः अपि तत्र न प्रवर्तते। ततः सूत्रं पठितं नृचान्यतरस्याम् इति। नुः परा झलादिर्विभक्तिः वोदात्ता विकल्पेन उदात्ता भवति इति सूत्रस्य अर्थः दृष्टः। नृभिर्येमानः इति च तत्र उदाहरणं दृष्टम्। एतावन्ति सूत्राणि गते पाठे पठितानि। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। झलादिरिति नन्वसति सप्तमी निर्देशे कथं पुनरत्र तदादिविधिः केवलझलात्मिकायाः विभक्तेरभावादेव तदादिविधिः। ननु तर्हि तदन्तविधिरस्तु का पुनर्झलन्ता विभक्तिः शसादिः सकारान्ता इति चेत् सत्यम्। षट् चतुर्भ्यो हलादिः इत्यतः आदिः वर्तते। दिवः परा विभक्तिर्नोदात्ता भवति। कीदृशी यस्याः झलादिः इति द्युभिः इति सावेकाचः इति वा ऊडितम् इति वा प्राप्तः स्वरः प्रतिषिध्यते। दिवे दिवे इति ऊडितं पदात् इति विभक्तिः उदात्ता इति एतावत्पर्यन्तं व्याख्याभागं च वयं गते पाठे पठितवन्तः। अधुना अस्माकं प्रत्ययस्वरप्रकरणस्य अग्रिमस्य पाठस्य आरम्भः भवति। पञ्चमः अयं पाठः प्रत्ययस्वरप्रकरणस्य अस्मत्क्रमे आरब्धः भवति। तत्र अग्रे सूत्रं भवति, मूले व्याख्यायाञ्च तित्स्वरितम् इति। तत्र सूत्रे पदद्वयम् अस्ति। तित् इति एकं पदं प्रथमाविभक्तेः एकवचनान्तं भवति। स्वरितम् इत्यपि प्रथमान्तमेव भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। त इत्यस्य सः तित्। समीचीनं। ततः अग्रे किं कथयति पश्यन्तु। निगदव्याख्यातम् इति। कोऽर्थः? नाम व्याख्यातः उच्चारणेनैव व्याख्यातमित्यर्थः। विषयः स्पष्टः अस्ति, अभिप्रायः स्पष्टः अस्ति, सूत्रस्य उच्चारणेनैव अस्य निगदेनैव व्याख्यातम् इदं सूत्रम्, अस्य सूत्रार्थः विशेषेण वक्तव्यः इति नास्ति। निगदं नाम कथनम्, उच्चारणं, तित्स्वरितं तावदेव। अत्र कः अर्थः कर्तव्यः? नाम तित् यः भवति तस्य स्वरितशब्दः भवति इति भावः। तित् प्रत्ययः स्वरितः भवति इति अर्थः स्पष्टः एव अस्ति इति भावः। सम्यक्। व्याख्यात्रा किमुच्यते? उदाहरणे चर्चा अग्रे क्रियते। उदाहरणम् अस्ति क्व नूनम् इत्यस्ति। सम्यक्। वयं जानीमः क्व इत्यत्र मूलतः शब्दः भवति किम् इति। ततः किमोत् इत्यनेन सूत्रेण किम् इत्यस्मात् अत् इति प्रत्ययः क्रियते। अपि च क्वाति इत्यनेन किम् इत्यस्य स्थाने क्व इति आदेशश्च भवति। क्व अत्, क्वत्, क्व अत् एवम्। अतः तु अ इत्येव अवशिष्यते। क्व इति रूपं सिद्धं भवति। सम्यक्। तत्र व्याख्याता अपि तानि मुख्यानि सूत्राणि स्मारयन्नस्ति। किमोत्, तित्स्वरितं, क्वाति इति किमः क्वादेशः इति तावदेव। अतः अत्र किं शब्दात् अत् इति प्रत्ययः उक्तः, तत्र
किमित्येतस्य स्थाने च क्व इति आदेशः कृतः खलु। आं तर्हि तद्धितप्रत्ययः अयम् इति कृत्वा यस्येति चैतन्येन क्व इत्यत्र विद्यमानस्य अकारस्य लोपः वक्तुं शक्यः। ततः क्व इति सिद्धे प्रकृतसूत्रेण तित्स्वरितम् इत्यनेन स्वरितत्वविधानं प्रकृते भवति। अतः क्व इत्यत्र विद्यमानः यः वकारात् परतः अकारः सः वर्तते स्वरितः इति अत्र अस्माभिः अवगन्तव्यम्। अयम् एतावान् विशेषः प्रकृते भवति। अधुना वयं तत्र अग्रिमं सूत्रं पठामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति तास्यनु इति। तत्र सूत्रं समग्रम् इत्थं भवति। पूर्वम् असकृतश्रुतं वर्तते, परन्तु पठामः अधुना। तास्यनुदात्तेङ्गितु क्षन्तव्यः। तास्यनुदात्तेङ्गितदुपदेशाल्लसार्वधातुकमनुदात्तमह्निमनोः। पुनः उच्चारयामि। तास्यनुदात्तेङ्गितदुपदेशाल्लसार्वधातुकमनुदात्तमह्निमनोः इति भवति। अस्य सूत्रस्य पदच्छेदः द्रष्टव्यः। ततः विग्रहं कुर्मः। तास्यनुदात्तेङ्गितदुपदेशात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। लसार्वधातुकम् इति प्रथमा विभक्तेः एकवचनान्तं भवति। अनुदात्तम् इति च प्रथमा विभक्तेः एकवचनान्तं भवति। अह्निमनोः इति षष्ठी विभक्तेः द्विवचनान्तं पदं भवति। व्याख्याता कथयति तास्यादीनां समाहारद्वन्द्वः इति। कथं तर्हि कर्तव्यः सः समाहारद्वन्द्वः इति चेत् तासिश्च अनुदात्तेत् च, तासिश्च अनुदात्तेत् च, ङित् च, अदुपदेशः च, एतेषां समाहारद्वन्द्वः प्रकृते भवति। तस्मात् तास्यनुदात्तेङ्गिददुपदेशात् एवं रीत्या अत्रापि अनुदात्तेत् इत्येतस्य अनुदात्तः इत् यस्य सः अनुदात्तेत् इति एवं रीत्या विग्रहः कर्तुं शक्यः। एवं खलु। ततः लसार्वधातुकम् इत्यस्य विग्रहः कथं? लस्य सार्वधातुकं, लसार्वधातुकं षष्ठी तत्पुरुषः अत्र अवगन्तव्यः। ततः अग्रे तत्र पदमस्ति अह्निमनोः, तस्य कथं पदच्छेदः? ह्नु च इङ च, ह्नु च इङ च ह्निमनौ, ह्नु इङ अनयोः यण नाम यणसन्धिः भवति, नाम अनयोः सन्धिकार्यं भवति। ह्नु इत्यत्र विद्यमानस्य उकारस्य वकारः भवति ह्नुविङ् इति जायते। ह्नुविङ् तस्य इतरेतरयोगदत्तः भवति इति कृत्वा ह्नुविङ्, ह्नुविङौ इति। ततः नया समासः भवति ह्नुविङौ, ह्नु च इङ च ह्निमङौ, ह्न्विङौ एवं खलु। किञ्चित् उच्चारणम् अत्र जागरूकतया कर्तव्यं भवति। ह्न्विङौ न ह्निमङौ, ह्न्विङौ एवं विग्रहः कर्तव्यः। तयोः ह्न्विङोः एवं तत्पुरुषसमासः, नै तत्पुरुषसमासः अत्र इतरेतरयोग इतरेतरयोगद्वन्द्वगर्भतत्पुरुषसमासः अस्मिन् पदे अवगन्तव्यः। सम्यक्। व्याख्याता किं कथयति? व्याख्यातुः अनुसारमपि पश्यामः। आदौ सामान्येन मूले सूत्रार्थः यः उक्तः तं पठित्वा आगच्छामः। किं कथयति? अस्मात् परं लसार्वधातुकम् अनुदात्तं स्यात् इति।
नाम तास्यनुदात्तम् इत्यादि यत् सूत्रे पञ्चम्यन्ततया उक्तं खलु, तास्यनुदात्तम् इददुपदेशात् परं, नाम अत्र ये परिगणिताः विषयाः तेभ्यः परं यत् लसार्वधातुकं वर्तते, नाम लस्य स्थाने सार्वधातुकसंज्ञकः कोऽपि आगतः वर्तते आदेशत्वेन, तद् अनुदात्तं स्यात्, नाम तस्य अनुदात्तस्वरः भवति इति भावः। तत्र विद्यमानः कोऽपि अच् चेत् तस्य अनुदात्तस्वरः भवति इति भावः इति सामान्येन सूत्रार्थः अवगतः। व्याख्याता सूत्रार्थं किञ्चित् विशिष्टया भाषया कथयन्नस्ति, अतः तमपि सकृत् शृणुमः। व्याख्याता कथयति, उपदेशग्रहणं सम्भवव्यविचाराभ्यां निदद्भ्यां सम्बध्यते। नाम प्रकृतसूत्रे उपदेशग्रहणं कृतमस्ति खलु, तास्यनुदात्तेन निददुपदेश, अतः सम्भवव्यभिचाराभ्यां, व्यभिचारे सम्भवः वर्तते येषाम्, अथवा सम्भवः व्यभिचारः वर्तते ययोः, ताभ्यां सम्भवव्यभिचाराभ्यां निदद्भ्यां, नाम ङिता अता च सम्बध्यते। नाम उपदेशावस्थायां किमुक्तं तत्र, अदुपदेशः इत्यपि अस्ति खलु, तासिश्च अनुदात्तेश्च ङिच्च अदुपदेशश्च, तर्हि नाम अत् चासौ उपदेशश्च अदुपदेशः, एवं तत्र कर्मधारय। परन्तु अयं किं कथयति, नाम उपदेशग्रहणं सम्भवव्यविचाराभ्यां निदद्भ्यां सम्बध्यते, न तास्यनुदात्तेद्भ्याम्, खलु। नाम यत्र व्यभिचारः भवितुमर्हति, अत्र व्यभिचारः कीदृशः नाम उपदेशः कश्चन यदि ङित् वर्तते, उपदेशे च यः अत् वर्तते, तादृशात् परस्य इति, तद् उदाहरणे तु स्पष्टीभवेत् इति चिन्तयामः। न च तास्यनुदात्ते तद्भ्याम्, एताभ्यां नाम उपदेशग्रहणं न सम्बध्यते। ङिदिति कर्मधारयः उपदिश्यते, न ङिदिति कर्मधारयः, एतदनन्तरं तत्र पूर्णविरामः स्थापनीयः, नैव तथा न, ङिदिति कर्मधारयः उपदिश्यते इति उपदेशः। तर्हि ङ च इत् च, ङ चैतद् इत् च इति एवं रीत्या प्रकृते ङित् इत्यत्र विग्रहः कर्तव्यः इति अयं कथयति। अग्रे च तस्याकारेण ङिता च विशेषणात् तदन्तविधिः। ओ तथा वा, नाम ङित् इत्यत्र तु कर्मधारयः ग्राह्यः, ङ चैतद् इत् च, तस्य अकारेण ङिता च विशेषणात् तदन्तविधिः। कस्य, उपदेश इत्येतस्य वा? नैव ङित् अपि च अत् इति वा, अकारेण ङिता च, तर्हि तस्य अकारेण ङिता च, तस्य नाम कस्य इति चेत् उपदेश इत्येतस्य, विशेषणात् तदन्तविधिः। तथा च सूत्रार्थः, अस्तु, यथा विग्रहाः व्याख्यात्रा बोधिताः तदनुसारं सूत्रार्थं कुर्वन्नस्ति, तस्य सूत्रार्थं श्रुत्वा व्याख्यातुः समग्रं विवरणम् इतोपि स्फुटं भविष्यति। कथयति, तथा च सूत्रार्थः तासेः अनुदात्तेतः ङिदुपदेशात् अकारान्तोपदेशात् च, एवम् सम्यक् नाम तासेः नाम तासि इत्यस्मात् परतः, अनुदात्तेतः नाम अनुदात्तेत यः वर्तते तस्मात् परतः, ङिदुपदेशात् अकारान्तोपदेशात् च, नाम ङिदुपदेशः यः वर्तते, अकारान्तोपदेशः च यः वर्तते तस्मात् परं लसार्वधातुकं यद् वर्तते तद् अनुदात्तं स्यात्। विङौ वर्जयित्वा, नाम हुनु अपि च इङ् इत्येतद्
वर्जयित्वा एवं खलु। तत्र ह्नुङ् इत्यपि ङित् भवति खलु, इङ् इत्यपि ङित् भवति खलु। अनयोः द्वयोः अत्र निषेधः उच्यते, वर्जनं क्रियते इति भावः। समीचीनम्। इति सूत्रार्थः मूले सामान्यतया यः उक्तः तया दृष्ट्या अपि व्याख्यात्राविशेषेण कस्य पदस्य कथं क्व सम्बन्धः वर्तते, कथं विग्रहः वर्तते इति यदुक्तं सूक्ष्मतया सूत्रार्थः यः उक्तः तदनुसारेणापि सामान्येन सूत्रार्थः अवगतः। अधुना क्रमशः प्रकृते उदाहरणानि पश्यामः। तत्र तासी मूले उच्यते खलु, तासी अर्थात् तासी इत्येतदादाय उदाहरणमुच्यते इति भावः। कर्ता, कर्तारौ, कर्तारः कृधातोः अनिट्कस्य कृधातोः तत्र लुटि तासी नमस्य तासी लुलुटोः इति आगच्छति इति वयं जानीमः सम्यक्। अतः कथयति, व्याख्याता कथयति, लुटः प्रथमस्य डारौ रसः एकवचने डित्वा टिलोपः। इतरत्र रिच इति सलोपः। एषा च प्रक्रिया अस्माभिः सुष्ठुतया पूर्वं पठिता एव वर्तते। आम्, तर्हि तत्र किमुक्तम्, अस्मात् परं लसार्वधातुकम् अनुदात्तं स्यात्। तत्र कर्ता, कर्तारौ, कर्तारः इत्यत्र तासी इत्यत्र कर्ता इत्यत्र तासी, कर्तारौ इत्यत्रापि तासी अस्ति, कर्तारः इत्यत्रापि तासी वर्तते। क्वचित् तस्य आस् इति टिभागः लुप्यते डित्तु सामर्थ्यात् भस्यापि टेर्लोपः इति एकवचने, द्विवचने बहुवचने च तत्र सकारस्य रिच इत्यनेन लोपः भवति एवं खलु। ततः परतः लसार्वधातुकम् इदानीं तत्र कर्ता इत्यत्र लसार्वधातुकं किं वर्तते इति चेत् तत्र तिप् नाम मूलतः लकारः अत्र लुट् भवति, तस्य लुटः स्थाने तिप् इति प्रत्ययः एकवचने द्विवचने तस् बहुवचने तत्र झि इति भवति खलु। अतः तस्य स्थाने सार्वधातुकसंज्ञकाः एते भवन्ति। तिंशित् सार्वधातुकम् इत्यनेन सार्वधातुकसंज्ञकाः इमे भवन्ति। एतेषां च स्थाने क्रमशः डारौ रस् एते आदेशाः जाताः वर्तन्ते। स्थानिवद्भावेन एतेषामपि तत्र सार्वधातुकत्वम् अस्ति एव एवं खलु। तासी इत्यस्य आर्धधातुकत्वं स्यात्, परन्तु एतेषां तु सार्वधातुकत्वम् अस्ति एव खलु तिंशित् सार्वधातुकम् इत्यनेन। अतः प्रकृते दास्यनुदात्तेङ् इतदुपदेशाल्ल सार्वधातुकम् एवं खलु। तत्र लसार्वधातुकानाम् एतेषां यः स्वरः वर्तते तस्य प्रकृतसूत्रेण अनुदात्तविधानं भवति एवं खलु। अतः तत्र उदात्तादनुदात्तस्य स्वरितः इत्यनेन तत्र स्वरितत्वविधानमपि अवगन्तव्यं भवति। समीचीनम्। यतः कृधातुः यः वर्तते तस्य स्वरः उदात्तः भवति धातोः इति पूर्वं पठितमेव अस्ति। मूले अग्रे कथयति, प्रत्ययस्वरापवादोऽयम् एवं खलु। तत्र उच्यते खलु प्रत्ययः परश्च आद्युदात्तश्च, अतः उदात्तः प्राप्तः भवति तस्य अयम् अपवादः भवति। द्वितीयः विषयः वर्तते तासी एतदनन्तरम् अनुदात्तः इति। तत्र कथयति, अनुदात्तेत् नाम अनुदात्तेत् इत्येतस्य उदाहरणमुच्यते इति भावः। य आस्ते इत्यस्ति, व्याख्याता कथयति इत्यत्रादादित्वात् छपो लुक् नाम अदादित्वात् छपो लुक् नाम आस इति धातुः वर्तते। अयं धातुः अनुदात्तेत् वर्तते। अत्र सकारात् परतः विद्यमानः अकारः सः
अनुनासिकः अनुदात्तश्च अतः तस्य इत् संज्ञा भवति, लोपः भवति। अनुदात्तेत् अयं धातुः वर्तते। समीचीनम्। रूपसिद्धिं वयं जानीमः। नाम प्रकृते अनुदात्तङ्गित आत्मनेपदम् इत्यनेन आत्मनेपदविधानं भवति। ततश्च प्रकृते नाम वयं पश्यामः, यदि अस्मात् परतः लसार्वधातुकं नाम लस्य स्थाने सार्वधातुकसंज्ञकः त इति प्रत्ययः यः अस्ति, तस्य प्रकृतसूत्रेण तास्य अनुदात्तङ्गितदुपदेशः लसार्वधातुकं सार्वधातुकनुदात्तमन्यमनोः इत्यनेन अनुदात्तविधानं भवति। अतः तकारात् परतः यः एकारः वर्तते तस्य उदात्तविधानं भवति। ततः उदात्तादनुदात्तस्य स्वरितः यदा धातुस्वरः अत्र उदात्तः वर्तते इति कृत्वा तेन स्वरितविधानञ्च अत्र जायते इति अस्ति अत्र विशेषः। अग्रिमः विषयः भवति सूत्रे ङित्। ङितः सम्यक् तत्र मूले उक्तं ङितः नाम ङितः परतः लसार्वधातुकस्य अनुदात्तत्वस्य उदाहरणमुच्यते इति भावः। कथयति अस्याप्युपदेशविशेषणानि अस्तु व्याख्याता तत्र दलकृत्यं प्रस्तुवन्नस्ति। वयमादौ उदाहरणं पश्यामः। ङितः अभिचष्टे अनृतेभिः इत्यस्ति। तर्हि प्रकृते स्वरविचारः यत्र कर्तव्यः वर्तते सः अभिचष्टे इति वर्तते। प्रकृते उपदेशावस्थायां यः धातुः भवति सः धातुः चक्षिं व्यक्तायां वाचि नाम ङित् वर्तते। सम्यक् अत्र अभि उपसर्गपूर्वकात् चक्षिङ् इति धातोः चष्टे नाम तत्र लटि तत्र प्रथमपुरुषस्य एकवचने अभिचष्टे इति रूपं भवति। एतच्च अस्माभिः चक्षिङः धातोः च प्रक्रिया विस्तरेण अस्माभिः तिङन्ते पठिता वर्तते। सम्यक्। अतः प्रकृते लसार्वधातुकभागः टे इति रूपेण प्रकृते नाम ष्टुत्वाद्यनन्तरं टे इति रूपेण श्रूयमाणः वर्तते। अतः टकारात् परतः यः अकारः वर्तते तस्य तास्यनुदात्तेङ्गितदुपदेशाल्लसार्वधातुकमनुदात्तमह्निवङोः सार्वधातुकमन्हिवङोः एव एतेन सूत्रेण अनुदात्तता भवति। ततः उदात्तादनुदात्तस्य स्वरितः इत्यस्य अवसरः अस्ति चेत् सः विषयः अपि अत्र द्रष्टव्यः। समीचीनं। व्याख्याता कथयति अस्याप्युपदेशविशेषणात् नेह नाम उपदेशावस्थायां यः ङित् भवति किं शृणुते जरितुर्हवम् अत्र श्नुः अतिदेशेन ङित् इति। अत्र श्नुः अतिदेशेन ङित् भवति, परन्तु उपदेशावस्थायाम् अयं शु धातुः यः वर्तते सः ङित् नास्ति। अतः प्रकृतसूत्रेण अत्र अनुदात्तता न भवति इति व्याख्यात्रा स्पष्टीकरणं कृतं। श्नु इत्यस्य अपित् सार्वधातुकं ङितवत् भवति, तिंशित् सार्वधातुकम् इत्यनेन सार्वधातुकत्वं भवति खलु। ततः तस्मिन् ङित्वम् अतिदिश्यते। यद्यपि यस्मात् धातोः नाम विकरणप्रत्ययस्य अङ्गत्वम् इति भवति खलु, विकरणसहितस्य अङ्गत्वं भवति। अतः प्रकृते अङ्गत्वं स्यान्नाम, परन्तु श्नु इति उपदेशावस्थायां ङित् न पठितः वर्तते, पश्चात् तस्य ङित्वम् अतिदिश्यते। सम्यक् यतः धातवः उपदेशावस्थायां ङितः पठ्यन्ते तदा श्नु इति विकरणप्रत्ययः ङितः न पठ्यते। अतः वस्तुतः अत्र श्नु इति प्रत्ययम् आदाय विचारः कर्तव्यः, न तु धातुमादाय विचारः कर्तव्यः। यतः ङितुदुपदेशात् इत्यनेन तत्र धातुः वा अथवा अन्यो वा भवितुम् अर्हति इति इत्येतस्मिन् विषये न उक्तं। स्पष्टतया तत्र उपदेशः भवेत्, उपदेशः च आद्योच्चारणं भवति इति वयं जानीमः। समीचीनम् इत्यस्ति विषयः। इदानीम् अग्रिमम् उदाहरणं पश्यामः।
अदुपदेशात् नाम अदुपदेशात् परतः लसार्वधातुकस्य अनुदात्तत्वस्य उदाहरणम् अधुना उच्यते इति भावः। पुरुभुजाचनस्यतम् इत्यस्ति। तर्हि तत्र चनस्यतम् इत्यत्र कर्तव्यः अस्ति विचारः। तत्र व्याख्याता कथयति चनः अन्नम्, अन्नार्थे एकः शब्दः नपुंसकलिङ्गे प्रयुज्यते चनस्, अन्नं तदात्मनः इच्छन्तम् इत्यर्थः। त्यच् नाम चनः आत्मनः इच्छति इत्येतस्मिन् अर्थे प्रकृते सुपात्मनः क्यचितेन क्यच् प्रत्ययः भवति। चनस्य इति धातुः सिद्धः भवति। अस्य धातोः अवर्णान्तता वर्तते। व्याख्याता कथयति लोट् थसस्तं शप् नाम द्विवचने इदं स च अनुबन्धस्य अनेकान्तत्वात् अदुपदेशः इति कथयति। अनुबन्धाः अनेकान्ताः नाम अवयवभूताः न भवन्ति। अतः यः शप् वर्तते चनस्य इत्यत्र, चनस्य तम् इत्यवस्थायां यः शप् वर्तते सः उपदेशावस्थायां नाम अकारान्ततां भजते। अदुपदेशत्वं शपः वर्तते इति कृत्वा ततः परतः विद्यमानस्य लसार्वधातुकस्य प्रकृतसूत्रेण तत्र अनुदात्तविधानं भवति इति भावः। सम्यक् उक्तमेव खलु प्रत्ययस्वरापवादः अयम् इत्यपि बुद्धौ स्थापनीयम् इति विशेषः। अग्रे किमुच्यते? आम्, तर्हि सर्वाणि उदाहरणानि सम्पन्नानि किम्? आम्, तासि अनुदात्तेत् ङित् अदुपदेशात् सत्यं सम्पन्नानि। अग्रे किं कथयन्नस्ति इति पश्यामः। व्याख्याता इङ्गितं करोति मूलं प्रति चित्स्वरोऽपीति। मूले उक्तं खलु चित्स्वरोऽप्यनेन बाध्यते। चित्स्वरः यदि कोऽपि अत्र प्राप्तः भवति चितः इत्यादिभिः तस्य अनेन बाधः क्रियते इति भावः। तत्र किम् उदाह्रियते? वर्धमानं स्वे दमे इति। तर्हि तत्र वर्धमानम् इति प्रयोगः अस्ति खलु। तत्र वृद्धुवर्धने इत्यस्मात् लट् तस्य लटस्य त्रिशानचा प्रथमासमानाधिकरण इत्यनेन शानच् इति आदेशः भवति, शप् भवति, तस्य सार्वधातुकसंज्ञा भवति, धातोः गुणः मुगागमः वर्धमान इति जायते। अदुपदेशावस्था वर्ध इत्येतस्य वर्तते। यतः अत्र यः शप् विहितः वर्तते तस्य अदुपदेशत्वं भवति कर्तरि शप् इत्यनेन। अतः लसार्वधातुकभूतः मान इति अस्ति। लटः स्थाने सः जातः वर्तते। सम्यक्। अतः प्रकृतसूत्रेण तत्र मान इत्यत्र नकारात् परतः विद्यमानः यः अकारः वर्तते तस्य अनुदात्तविधानम् अत्र अवगन्तव्यं भवति। अतः एव अनुदात्तचिह्नविशेषं भवन्तः तत्र मूले अपि द्रष्टुं शक्नुवन्ति। सम्यक्। वर्धमानं स्वेदमे। ततः व्याख्याता किं कथयति इति पश्यामः। वर्धमानम् इति आदाय अपि व्याख्याता विचारं कुर्वन्नस्ति। अस्माभिः सामान्यतया तावता विचारितम्। अधुना व्याख्यातारं पश्यामः। कथयति चित्स्वरस्यावकाशः, चित्स्वरस्य अवकाशः चलनः न। चित्स्वरस्य अवकाशः अन्यत्र अस्ति एव खलु। एवं खलु अदुपदेशात् परतः एवं लसार्वधातुकं भवति तदा तु तस्य बाधः भविष्यत्येव। तास्यनुदात्तङ्गित् तदुपदेशात् लसार्वधातुकं इत्यनेन सूत्रेण इति भावः। व्याख्याता कथयति चलन इति एतदादाय चित्स्वरस्य अवकाशविषये कथयन्नस्ति।
चलनशब्दार्थादकर्मकाद्युच् युजन्तः अयं शब्दः चलनः इति भावः। अस्यावकाशः आस्ते इत्यादौ कस्य तास्यनुदात्तम् इत्येतस्य वा। अस्तु, वर्धमानम् इत्यत्र तु अयं निघातः चित्स्वरं बाधते, नाम निघातस्वरः तास्यनुदात्तम् इत्यनेन क्रियमाणः अस्ति खलु। अनुदात्तः नाम निघातः। किमुच्यते? निघातश्चित्स्वरं बाधते परत्वादिति भावः, परत्वात् बाधते। वर्धमानम् इति वृद्धौ लटश्शानच् शप् आने मुकु इति मुकु न चात्र मुकाव्यवधानं यद्यकारस्य आगमः मुकु तदाकारोपदेशात् परं लसार्वधातुकमिति सिद्धो निघातः। सम्यक्, तस्यैव अवयवभूतः भवति खलु सः स्वावयवेन व्यवधानाभावात्। तस्यैव अवयव केन न्यायेन? तदागमन्यायेन। तदागमास्तद्गुणीभूतास्तद् तद्ग्रहणेन गृह्यन्ते इति परिभाषाद्वारा। अग्रे गच्छति, यद्यकारान्तस्य अङ्गस्य भक्तः मुकु तदा, नाम अकारान्तमङ्गं यद् वर्तते तस्य भक्तः नाम तस्य अवयवः मुक् यदि स्यात् तदा अदुपदेशलसार्वधातुकमात्रापेक्षत्वादन्तरङ्गस्वरं प्रति अकारान्तविशिष्टाङ्गप्रत्ययापेक्षस्य बहिरङ्गस्य मुको सिद्धत्वात् सिद्धो निघातः। नाम एवं प्रकारान्तरेणापि यत्र निघातः साधितः वर्तते, परन्तु मुक् यस्य विहितः तस्य एव अवयवत्वेन खलु भवति। परन्तु आम्, वस्तुतः आने मुक् इत्यनेन यः मुक् विहितः सः आने परतः अङ्गस्य अतः मुगागमः भवति इति खलु उच्यते। अङ्गस्य अतः मुगागमः स्यात् आने परे, तर्हि प्रकृते वस्तुतः वर्ध इत्येतस्य खलु मुगागमः भवति। तर्हि मुकाव्यवधानं भवेत् इति पूर्वपक्षः अत्र उपस्थाप्यमानः वर्तते। तर्हि पश्यन्तु किं कथयति। पुनः व्याख्यातुः पङ्क्तिं पश्यामः। नाम वर्धम् आन इति भवति खलु, तर्हि अदन्तत्वं न भवति खलु, तर्हि ततः परतः नाम अदुपदेशत्वं न लभ्यते, ततः परतः साक्षात् लसार्वधातुकस्य अलाभे तत्र मकारेण व्यवधानं भवति खलु, अतः लाभो न भवति, परत्वं न प्राप्यते इति भावः। पुनः पश्यामः, यद्यकारस्य आगमः यदि अकारस्य आगमः मुक् तदाकारोपदेशात् परं लसार्वधातुकं सिद्धो निघातः। लसार्वधातुकमिति सिद्धो निघातः स्वावयवेन व्यवधानाभावात्, नाम स्व अवयवेन व्यवधानं न भवति। अस्तु, यद्यकारान्तस्य अङ्गस्य भक्तः मुकु नाम तस्य भक्तः तस्य अवयवः भवति, तदा अदुपदेशलसार्वधातुकमात्रापेक्षत्वात् अन्तरङ्गं प्रति अकारान्तविशिष्टाङ्गप्रत्ययापेक्षस्य बहिरङ्गस्य मुखः असिद्धत्वात्। एवमेवं मुखः असिद्धत्वात् अत्र उच्यते। अतः असिद्धत्वात् प्रकृते तत्र अस्य निघातस्य प्रवृत्तिः भवितुमर्हति इति अन्यः पन्थाः, अन्या युक्तिः अपि अत्र आश्रिता दृश्यते इति भावः। समीचीनम्। इदानीं दलकृत्यानि कानिचन यानि मूले उच्यमानानि सन्ति तेषां विषये चर्चां कुर्मः। व्याख्याता तु कथयति हत इति मूले पश्यामः। ततः अपि पूर्वमेकं दलकृत्यम् अस्ति, तास्यादिभ्यः किम् इति अभिवृधे गृणीतः इत्यस्ति। नाम तासि अनुदात्तेत् ङित् अदुपदेश एतस्मात् परतः एव लसार्वधातुकं किमपि स्यात् इति भावः। एवं खलु, गृणीत इत्यत्र तथा न लभ्यते, यतः अत्र तः इति यः वर्तते सः गृणी एतस्मात् परतः वर्तते। अत्र गृणी इत्यत्र न तु तासी वर्तते, न च अनुदात्तेत कश्चन वर्तते, न च ङित् वर्तते, न च अदुपदेशः कोऽपि नास्ति। अतः इतः परतः विद्यमानस्य तत्र अयं निघातः न भवति, अपि तु तस् इत्येतस्य तदेव उदात्तत्वात् शेषनिघातः भवति। प्रत्ययः परश्च आद्युदात्तश्च, एवं खलु इति अवगन्तव्यम्।
अग्रे कथयति उपदेशग्रहणात् नेह हतो वृत्राण्यार्या। नाम प्रकृतसूत्रे उपदेशग्रहणं कृतं वर्तते। एवं खलु तस्य अत् इत्यनेन सह सम्बन्धः वर्तते। नाम तत्र हतः इत्यत्र हकारात् परतः यः अकारः वर्तते तस्मात् परतः यः लसारवधातुकभूतः वर्तते, हन्ति हतः घ्नन्ति एवं रीत्या तत्र क्रियापदं भवति खलु। अतः प्रकृते तः इत्येतस्य निघातो न भवति। कुतः? यतः हन् इति यः वर्तते नाम हतः इत्यत्र हकारात् परतः यः अकारः वर्तते सः उपदेशावस्थायां न पठितः वर्तते। उपदेशावस्थायां तु अयं धातुः नान्ततां भजते, न तु तत्र अकारान्ततां भजते। आं प्रकृते नलोपानन्तरं तत्र हकारात् परतः अकारः दृश्यते, तस्मात् अकाराच्च परतः लसारवधातुकभूतः तस् इति दृश्यते। परन्तु उपदेशावस्थायाम् अयं नाम अस्य धातोः अन्ते अकारः भवेत्, यथा शप् इत्यादीनाम् अन्ते भवति, तद्वत् नास्ति खलु इति भावः। व्याख्याता अत्र किं कथयन्नस्ति इति पश्यामः। यद्यपि अनुदात्तोपदेश इत्यनुनासिके लोपे कृते, अनुदात्तोपदेशवनितनोत्यादीनाम् अनुनासिकलोपो झलिङीति इति अस्ति खलु, हन् धातोः प्रसङ्गे अथवा प्रसङ्गान्तरेषु अपि असकृत् तत्सूत्रम् अस्माभिः पठितं। कथयति इति अनुनासिकलोपे कृते सत्यकारान्तात् परं लसार्वधातुकं भवति, तथाप्युपदेशग्रहणान्न भवति इति। न हि हन्तिरदन्तः उपदिश्यते। नाम हन् धातुः यः वर्तते सः अदन्तो न भवति, अदन्तत्वेन नोपदिश्यते इति भावः। सः तु नान्तत्वेन उपदिश्यते इति भावः। समीचीनं। ततः कतीह पचमाना इति व्याख्याता इङ्गितं करोति। मूले तत्र उक्तं लग्रहणं किं लसार्वधातुकम् इत्युच्यते खलु। अतः लग्रहणं कुतः कृतं वर्तते? तर्हि तत्र पचमाना इत्यत्र विचारः अस्ति। कथयति ताच्छील्यवयोवचनशक्तिषु चानश, अत्र चानश इति प्रत्ययः वर्तते। क्वचित् तु कतीह निघ्नानाः इति दृश्यते। निघ्नशब्दात् आचारकुवन्तात् छान्दसो मुगभावः को निघ्नाना इत्यत्र, तत्तु तास्यादिभ्यः परत्वाभावात् चिन्त्यं। नाम सः पाठः न उच्यते, सः पाठः न युज्यते इति भावः। परन्तु तत्र ताच्छील्यवयोवचनशक्तिषु चानश इति उक्तं खलु। सः यः चानश वर्तते सः चानश लस्य स्थाने न विधीयते। यथा तत्र शानच् इति प्रत्ययः लटश्चतुर्शानचावत् प्रथमासमानाधिकरण इत्यनेन लटः स्थाने विधीयते। तद्वद् अयं चानश् इति यः प्रत्ययः वर्तते सः साक्षात् धातोः विधीयते, लस्य स्थाने न विधीयते इति कृत्वा प्रकृते पच इत्यत्र यः शप् वर्तते ततः परतः शानचः यः अच् वर्तते अन्त्यः, तस्य स्थाने प्रकृतसूत्रेण निघातः भवितुं नार्हति। तत्र प्रत्ययस्वरः एव द्रष्टव्यः। अतः अत्रापि निघातः यथा न स्यात् तदर्थं तत्र लग्रहणं कृतं सूत्रे। नाम लस्य स्थाने यत् सार्वधातुकं भवति तदेव। चानश् इत्यस्य यद्यपि षित्वात् सार्वधातुकसंज्ञा वर्तते, परन्तु लस्य स्थाने आगतः अयं चानश् नास्ति इति भावः। समीचीनं। ततः सार्वधातुकम् इति कुतः उच्यते तद्विषये अपि विचारः क्रियते। शिष्ये इत्यस्ति। व्याख्याता कथयति शिष्ये एरनेकाचः इति यणादेशः, लिट् च इति आर्धधातुकम् एतत् इति। शिष्ये इत्यत्र शीङ् धातुः भवति। यदुपदेशः
अस्ति सः धातुः नाम ङ इत् भवति यस्याम् अवस्थायां तथा निर्दिष्टं वर्तते, परन्तु प्रकृते लिटस्तझयोरेशिरेच् एवं खलु। अत्र एकारः यः दृश्यते नाम लस्थाने विहितः यः तस्य च यः एष्, तस्य सार्वधातुकत्वं न भवति। कुतः? लिट् लकारः अयं वर्तते, लिट् च इत्यनेन अस्य आर्धधातुकत्वं वर्तते। अन्याः सर्वाः योग्यताः अत्र वर्तन्ते, परन्तु लस्य स्थाने विहितः यः वर्तते तस्य च ए तस्य अत्र नाम सार्वधातुकत्वं न वर्तते, परन्तु आर्धधातुकत्वं वर्तते इति कृत्वा सार्वधातुकग्रहणं यदि सूत्रे न क्रियेत तर्हि प्रकृतेऽपि अनिष्टः निघातः स्यात्, तन्मा भूत् इत्येतदर्थम् सार्वधातुकग्रहणं कृतम् इति भावः। समीचीनं। ततः अग्रे पठामः। अग्रे मूले तत्र अह्नविङोः किम् इति कुतः उच्यते? अह्नविङोः इति किमत्? हनुते यदधीते एवं खलु। तत्र ह्नुङ् इति धातुः ङित् भवति। अधीते इत्यत्रापि अधिपूर्वकः इङ् अध्ययनार्थकः धातुः ङित् भवति। अतः उभयत्रापि ङित्वात् तत्र यदि अयं प्रतिषेधः न स्यात् तर्हि हनुते यदधीते इत्यत्र उभयत्रापि ते इत्यस्य स्वरस्य अचः अनुदात्तस्वरः नाम निघातः स्यात्, स तु नेष्टः इति कृत्वा अह्नमिङोः इति तत्र प्रतिषेधः अयम् उक्तः सूत्रे इति भावः। सम्यक्। आम्, व्याख्याता कथयति यदधीत इति यदधीते अत्रैव नाम प्रतिषेधे तत्र अह्निमङोः इत्यस्यैव तत्र उदाहरणत्वेन यदुक्तं वर्तते तस्य नाम दलकृत्यत्वेन यदुक्तं वर्तते तत्र विचारं कुर्वन्नस्ति। किं कथयति? यच्छब्दप्रयोगः नाम यदधीते इत्यत्र यत् शब्दस्य प्रयोगः कुतः? अधीते इत्येव साक्षात् उदाहरणं वक्तुं शक्यते खलु इति चेत् कथयति यच्छब्दप्रयोगः निपातैर्यद्यदिहन्त समग्रं सूत्रं कथं भवति? निपातैर्यद्यदिहन्त कुविच्चेत्यन् कच्चिद्यत्र युक्तम्। एतत् सूत्रम् अग्रे पठिष्यते अस्माभिः। कथयति इति निघातप्रतिषेधार्थः एवं खलु। एतैः निपातैः न निहन्यते नाम निघातो न भवति इति यच्छब्दप्रयोगः तदर्थः कृतः वर्तते। अत्र प्रत्ययाद्युदात्तत्वमेव इति कथयति। ततः अस्मिन् विषये एतावन्तमेव विषयम् उक्त्वा ततः वार्तिकम् अधुना अग्रे पठति ग्रन्थकारः। मूले अस्माभिः वार्तिकं द्रष्टुं शक्यते। विन्दीन्धिखिदिभ्यो नेति वक्तव्यं, विन्दीन्धिखिदिभ्यो नेति वक्तव्यं। सम्यक्। के धातवः? विन्दि, इन्धि, ततश्च खिदि एते धातवः पठिताः वर्तन्ते। क्रमशः धातून् एतान् नाम इकानिर्दिष्टान् एतान् धातून् व्याख्याता परिचाययति विदविचारणे। इन्धीदीप्तौ खिददैन्ये इति त्रयः अनुदात्तेतः। एते त्रयः धातवः अनुदात्तेतः वर्तन्ते। सम्यक्। तेभ्यः परस्य सार्वधातुकस्य अनुदात्तत्वे प्राप्ते केन? तास्य अनुदात्त्यङ्गितोपदेशाल्ल सार्वधातुकमनुदात्तमन्यमनोः इत्यनेन आह विन्दीत्यादि एवं खलु। वार्तिकम् अस्माभिः पठितमेव। नाम तस्य अर्थः अपि व्याख्यात्रा उच्यमानः अस्ति। कथयति एभ्यः परस्य लसार्वधातुकस्य अनुदात्तत्वं नेति वक्तव्यम् इत्यर्थः।
लसारुधातुकस्य अनुदात्तत्वं प्रकृते न भवति इति अस्य वार्तिकस्य अर्थः भवति इत्यस्ति। उदाहरणानि क्रमशः पश्यामः। इन्धे राजा, तर्हि प्रकृतेपि तद् इन्धे इति कस्य उदाहरणमस्ति? इन्धी इत्येतस्य इदमुदाहरणं प्रदत्तं वर्तते। वस्तुतः अत्र ग्रन्थकारेण एकमेव उदाहरणं दत्तमस्ति, यद्यपि उदाहरणं तत्र विदधातोः अपि भवति, खिदधातोः अपि भवति। मूले तत्र पश्यामः खलु, इन्धे राजा एवं खलु। तर्हि इन्धी तत् अदुपदेशत्वात् प्रकृते नैव, अदुपदेशत्वं तु चिन्तनीयम्। अनुदात्तेतः अनुदात्तेत अयं ग्राह्यः एवं खलु। ईकारः यः अस्ति सः अनुदात्तः उपदेशावस्थायाम् एवं खलु। तासेः अनुदात्तेः ङितुदुपदेशात्, अनुदात्तेतः ङितुदुपदेशात् अकारान्तोपदेशाच्च। यद्यपि उपदेशसम्बन्धः अनुदात्तेत इत्यनेन न कृतः वर्तते, परन्तु ईकारस्य इति संज्ञा अनुदात्तेत्वादेव खलु भवति। न इति संज्ञकः सः अनुदात्तभूतोऽपि वर्तते, अतः एव अनुदात्तङ्गितात्मनेपदम् इत्यनेन तत्र आत्मनेपदप्रत्ययः भवति खलु। अतः तास्यनुदात्तङ्गितदुपदेशात् लसारोधातु इत्यादि सूत्रद्वारा प्रकृते लसारोधातुकस्य अनुदात्तता प्राप्ता भवति। परन्तु विन्दीन्धी खिदिभ्यो नेति वक्तव्यम् इत्यनेन तत्र नाम तस्य अनुदात्तेत्वस्य निषेधः वक्तव्यः इति भावः। इदं वार्तिकं काशिकायां तु तावत् न दृश्यते, परन्तु ग्रन्थान्तरे द्रष्टव्यं, नाम भाष्यादिषु स्यात्। तत्रैव अस्य अन्यानि उदाहरणानि, नाम अन्यानि उदाहरणानि तु स्पष्टान्येव किल। इदानीं यथा इन्धी इति धातोः इदमस्ति खलु, तर्हि विद् खिद् इति धातुद्वयं यद्भवति खलु, तर्हि विद् विचारणार्थकः अत्र गृहीतः वर्तते खलु। स च रौधादिकः, अतः विन्ते इति प्रयोगः तत्र द्रष्टुं शक्यः। अपि च खिद् दैन्ये इति वर्तते, खिदि, अतः तस्य खिद्यते इति उदाहरणं चापि अत्र अवगन्तुं द्रष्टुं वा शक्यते। व्याख्यात्र किम् उक्तं? विन्दि एभ्यः परस्य लसार्वधातुकस्य अनुदात्तत्वं नेति वक्तव्यमित्यर्थः। अस्तु, मूले कथयति, एका पङ्क्तिः इतोपि अस्ति। किं कथयति? एतच्च अनुदात्तस्य च एवमेवमेवमेव, सम्यक् अत्र नास्ति, अत एव काशिकायां नास्ति, काशिकायां प्रकृते नास्ति, नाम तास्यनुदात्तम् इत्यत्र नास्ति। एतच्च अनुदात्तस्य च यत्रोदात्तलोपः इति सूत्रे भाष्ये स्थितं, तत्र इदं वार्तिकं वर्तते। तास्यनुदात्तम् इत्यत्र नास्ति, सम्यक्। अत एव काशिकायामपि प्रकृते नास्ति, काशिकायामपि कदाचित् अनुदात्तस्य च यत्रोदात्तलोपः इत्यत्र कदाचित् स्यात्। काशिकायामपि, भाष्ये तु अस्ति एव, भाष्ये तु दीक्षितः कथयन् अस्ति एव, सम्यक् इति अस्ति। एतावान् विशेषः अस्मिन् तास्यनुदात्तम् इति सूत्रे, प्रकृते च वार्तिके। समीचीनम्। अधुना वयम् अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमसूत्रस्य उदाहरणे चर्चां कुर्वन्नस्ति। वयं तावत् सूत्रं पठित्वा तस्य अर्थं विज्ञाय ततः परम् उदाहरणचर्चां करिष्यामः। आम्, तत्र मूले दृश्यते सूत्रम् आदिस्सिचोऽन्यतरस्याम् इत्यस्ति। तदिदं सूत्रं तास्यनुदात्तम् इत्यादि सूत्रसमनन्तरमेव अव्यवहितम् अष्टाध्याय्याम् अस्ति। सम्यक्। आम्, तर्हि प्रकृतसूत्रस्य
पदपरिचयमादौ प्राप्नुमः। आदिः इति प्रथमाविभक्तेः एकवचनान्तं भवति, सिचः इति षष्ठीविभक्तेः एकवचनान्तं भवति, अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययम् इदं भवति। एवं खलु। कर्षात् तोऽङ्ह्योऽन्त उदात्तः इत्यतः उदात्तः इति अनुवर्तते। कः सूत्रार्थः? व्याख्याता कथयति। सिजन्तस्य आदिरुदात्तः वा, नाम यस्य अन्ते सिच् भवति, सिचः अन्यतरस्याम् इत्युक्तं खलु, तदन्तविधिना अयमर्थः लभ्यते। सिजन्तस्य यस्य अन्ते सिच् भवति तस्य आदिः यः अच्, तस्य उदात्तः भवति, उदात्तविधानं भवति इति। एवं खलु। तच्च विकल्पेन भवति इत्यपि न विस्मर्तव्यम्। किमुदाह्रियते? यासिष्टं, तत्र मूले आदिरुदात्तत्वस्य न, आदिः नाम आदिरुदात्तत्वाभावपक्षस्य उदाहरणं दृश्यते। यथा तत्र यकारात् परतः अनुदात्तः दृश्यते खलु, आकारः, तर्हि सः शेषनिघातेनैव लब्धः स्यात्। अतः वा इत्युक्तं खलु, तर्हि वा इति चेत् चर्चा, तर्हि अस्ति नास्ति इति उभयथापि तत्र पक्षद्वयम् उपस्थितं भवति खलु। अतः तत्र उदात्तत्वाभावपक्षीयम् इदम् उदाहरणं, तत्रापि आद्युदात्तत्वाभावपक्षीयम् इदम् उदाहरणम् इति वक्तव्यं। व्याख्याता किं कथयति इति पश्यामः। मूले तु यासिष्टं वर्तिरश्विन अस्तु, कथयति या प्रापणे इति धातुः भवति, ततः लुङः थसस्तं, नाम लुङः थस् विधीयते, तस्य तम् इति आदेशः भवति। चिलिलुङि, चिलि इति विकरणप्रत्ययः भवति शपं प्रबाध्य। च्लेः सिच् आदादिकः खलु, आमामाम्, तत्र शप् भवति, परन्तु अधिप्रवृत्तिभ्यः शपः, परन्तु लुङि तस्य निमित्तत्वाभावात् प्रवृत्तिः न भवति, अतः साक्षात् तत्र विकरणचिलिप्रत्ययः भवति। अस्तु, सम्यक्। चिलिलुङि चिलेः सिच् यमर्मनमातां सक्च इति इट् सकौ, सूत्रेण इडागमः सक् च भवति। सम्यक्। बहुलं छन्दस्य माङ्योगेऽपि इत्यडवभावः, नाम अडागमः प्रकृते छन्दसि न भवति इति। यद्यपि लुङ् तथापि प्राप्तः अट् न भवति इति भावः। इदम् आद्युदात्तत्वाभावे उदाहरणम्। आम्, तर्हि प्रकृते यासिष्टम् इति सिद्धं खलु। या सक् इट् सिच् तं, सन्धिकार्यादिकं कृत्वा अङ्गकार्याणि च अत्र विधाय यासिष्टम् इति रूपं सिद्धं भवति। तर्हि आद्युदात्तता यस्मिन् पक्षे न भवति तत्र इदं। तर्हि सिष्टा इत्यत्र टा इति प्रत्ययः वर्तते खलु, अतः प्रत्ययस्य उदात्तता प्रकृते भवति। एवं खलु। ततः शेषनिघातः भवति। ततः यकारात् परतः आकारः, सकाराच्च परतः यः इकारः, तस्य प्रकृते तत्र अनुदात्तता भवति, उभयोः अनुदात्तत्वं भवति इति भावः। व्याख्याता कथयति आद्युदात्तत्वे तूदाहरणान्तरं मृग्यम्। एवं खलु। नाम प्रकृते, नाम वेदे वा अन्यत्र वा क्व वा तादृशम् उदाहरणं क्वापि तत्र अस्ति वा स्याद् वा यत्र आद्युदात्तविधानं स्यात्, नाम सिजन्तस्य आद्युदात्तता स्यात् इति। यतः प्रकृते मूले तु तत्र आद्युदात्ताभावपक्षीयम् उदाहरणमुक्तं वर्तते इति खलु स्पष्टीकरणं कृतम्। अतः तत्तु मृग्यं, तद् द्रष्टव्यम्, अन्वेष्टव्यम् इत्यस्ति। तदर्थं वाङ्मयः एव प्रमाणं भवति, अस्माकं स्वाध्यायः एव प्रमाणं भवति, अथवा तादृशः प्रयोगः भवति इत्यत्र ऋषिः पाणिनिः तु प्रमाणम् अस्ति एव। समीचीनम्। एतावान् विशेषः आदिस्सिचोऽन्यतरस्याम् इति सूत्रगतः अत्र अवगन्तव्यः। इतोपि सूत्रद्वयम् अस्य प्रकरणस्य अवशिष्यते।
तत् वयम् अग्रिमे पाठे पठिष्यामः। प्रकरणं चैतत् उपसंहरिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंहृतिं प्रति नीयते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणोऽपि भुर्विजयतेतराम्। एवञ्च प्रत्ययस्वरप्रकरणस्यास्य अस्माकं क्रमे पञ्चमः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं सूत्रमादाय पुनः उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।